ಎಲ್ಲರಿಗೂ ನನ್ನ ಪ್ರಣಾಮಗಳು ನನ್ನ ಹೆಸರು ಆದಿ ನನ್ನ ಹೆಸರು ಋತ್ವಿಕ್ ಭಗವದ್ಗೀತೆ ಅಧ್ಯಾಯವೊಂದರ ಇಪ್ಪತ್ತೊಂದನೇ ಶ್ಲೋಕದಿಂದ ಮೂವತ್ತನೇ ಶ್ಲೋಕದವರೆಗೂ ಹೇಳುತ್ತಿದ್ದೇವೆ ಓಂ ಶ್ರೀ ಪರಮಾತ್ಮನೇ ನಮಃ ಅದ ಪ್ರಥಮೇಶ अर्जुन उवाच सेनयोरुभयोर्मध्ये रतं स्थापय मेच्युत यावदेतान्निरीक्षेऽहं योद्धुकामानवस्थितान् कैर्मया सह यो दव्यम् अस्मिन् इन्द्रणसमुद्यमे योत्समानानवेक्ष्येऽहं येत्रेत्र समागता ष्ट्रस्य दुर्बुद्धेः युद्धे प्रियषिकेशवः सञ्जय उवाच एवमुक्तो हृषि केशः गुडाकेशेन भारतसेनयोरुभयोर्मध्ये स्थापयित्वा रतोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षितान् वाच पार्थ पश्यैतान् सवेतान् कुरुनिति तत्रा पश्य स्थितान् पार्थः पितृ न पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् स श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः निरमब्रवीत अर्जुन उवाच दृष्ट्वे मम स्वजनं कृष्ण यत्सं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशिष्यति वेपतुश्च शरीरे मे रोमहस्यश्च जायते गाण्डीवं संस्तदेहस्तात् त्वक्षैव परिदह्यते न च शक्नोम्यवस्थातुं हरे कृष्ण